श्री सचिदानंद सद्गुरो साईनात् महाराजगी देवने पंचारथे करो

कैसा भाव तया तैसा अनुभव कावि से दया ग्रहण ऐसे तुझे हे माव तुझे हे माव आरती साए बामा कृमच नाम ध्याता हरे सर्व श्रोते व्यथा गाधव पर मर्गदाविषे अनाथाविषे अनाथाले योगे अवतार स्वगुण पर ब्रह्म सात्ार भवदृणदालासे स्वामी दत्त दिगम्बर दत्त दिगम्बर आरति साई बाबा आठा दिवस गुरुवार भक्त करे देवारे प्रभु पद पहाबया भगवया नि

निर्मल दोयनिन शुका आदावे माद्वाया सम्मा अपूली बाक, अपूली बाक, आर निसाइ बामा, सुख्यादा तार दिवा, चर नर्यादा क्ता वि सा आरति सा जय देव जयदेवावधूता सा अवधूतार तव चरीतो माता जय देव जय देव अवतर सीतो मा तु भजनी दाविशना लीलाख्यरूपा हरसिकट दीनरजनि जय देव जय देवदत्ता अवधूता साहि अवधूता कोणनिकर तव चरणि तु माता जय देव एका दर्शनत्वादिधरे संशयनिरसनया तद वैता धालविरे कोपि चन्दा मन्दाचि उद्धरिले कोऽपि न वंशे धनमदिनोतारियले जय देव रत्ता नावधूताः सायि अवधूता कोणनि कर तव चरणी प्रेवितो माता तत् विवना च काहि दा मायासि पुनरपिनर्देहि पाहसि दो हिन्दु यवनाहि आत्मतवाने विषयात्मतवाने व्यापकहासाय जय देव नयरे वरन्तावधूताः काहि अवधूताय भावे परमायामोहित धन मोधन धनि भावे सत्कृपये सकलाञ्जय सङ्कन निरसावे निशिल दरिदे द्वज सदसुराने भावे जय देव दय रेव दत्ता अवधोतायै अवधोताय रो कर तव चरणि देवी तो माताय जय देव दय रेव शरण पुर साबा भाव पुण्डलीकदा पुण्डली कदा भाव पुण्डली कदा राबाम

कृष्ण राम न रं मासुरे वं हरे श्रीनरं मधु वं वं कामल्लम जानजे न कमरमधुरं हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्री दत्त हरि ओम् ेन जाज्ञमयदन्तरे वा सानि धर्मानि प्रदमान्यासन तेहना बन्महिमान सजन्त यत्र बुर्वे साध्यासन दिदेवाहां ओम राजा धिराजाय प्रसय साहिने नमः वयं वै स्रवनाय पुरमहे समे कामान काम कामाय महिया कामे स्वरो वै स्रवनो ददादु राज मै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्रा जम्भो जं स्वारा जम् वै राजम् पारमेष्टम स्यात् सार्वभौम सार्वा विशार्धा परार्धात् पृथिव्यै समुद्र पर्यन्ता या हि कर्णाडित तदभ्ये स शलोक विहितो मरुतः परमेष्ट मरुतस्याम सङ्ग्रहे आवेक्षितस्य काम परे देवा समासर इति श्रीनारायण वासरे चनानन्द सद्गुरु सायिनाथ महाराज ते जनन्ता तुलाते कसेरे स्वाव अनन्ता तुलाते कसेरे नमाव्य अनन्त शिवे शे स माता नमस्कार साष्टायक श्री साय माता स्वरावे स्वभावे सा स्वभावे करावे जगातारुनि मायता नमस्कार साष्टाङ्गी साय ना वसे दोषदाता वया सन्त लीला विषयत्यलोकान् परे दोषनाला परे अन्तरित्या कैवल्यदाता नमस्कार साष्टाङ्गी श्री सा नाथा परालाधरागन् महामानवाचा धरा सार्धका साधने भूतसा च प्रेमा घराया अहन्ता नमस्कार साष्टाङ्गश्रेसाय नाता धरा वे करे सा न अल्पज्ञबाला धरा

सदार गले चे स्वर पे मिलाल करे रास करे रास मैं नाथा नमस्कार साष्टांग श्री साई नाथा तुला माग तो माग ने एक जावे करा जोड़ी तो दिन अंत्यंत भावे पवित्र हनीराज हाथारे आता साये गर्परा अक्षयरूपवतारा सर्वहि वा श्रुतिसारा

नरजरे रक्षसि सङ्कटवानुशान गुरुरायाषय करे नयनाया गुरुकुखे हि पायासि हरि गुणगाया ऐ सा स्वरूपं चिदानन्दकन्द जगत् स्वस्तान संहार हे त्वं स्वभत्रे छयामान सुन्दरे शयन्त नमामीश्वरं सायिनाथ भवन्तं समार्ताण्ड दिप्य मनोमाददितं पुनर्ध्यानगम्यं जगद्व्यापकम् निर्मलम् नमामेश्वरं सद्गुरं सायनादं स्वमाम्मदनार्दतानां जनानां स्वमादाश्रितानां स्वभक्ते प्रियाणां स्वभारणार्थं गरौ सद्भवन्तं नमामेश्वरं सद्गुरं सायनादं सदानिं वरुक्षस्य सुधास्रा विनन्ते त्वमपि अप्रियन्त गुरु कलपवृक्षादिकं साधयन्त नमामेश्वरं सद्गुरुं सायिनाथ सदा कलपवृक्षस्य तस्यादि मूले भवदभाव प्रदन्त मामेश्वरं सत्पुरं सायनाथ अनेका श्रुता चलीलाविलासै समावेशृते सा न मास्वप्रभाव अहं वाहीनं प्रसन्नात्मभाव न मामेश्वरं सत्पुरं सायनाथ सदामेश्वरमायाममेवाभिराम सदा स जनैः संस्तुतं स नमगमे प्रदत्तं नमामेश्वरं सद्गुरं सायिवातम् अजन्ताद्यमेकं परप्राम साक्षात् स्वयं स नवम राममेवामतिर्न मम शरात् पुनता प्रमोढम् स्वकृपा निरेखा सर्वार्थसिद्धप्रदा युष्मत्पादरजः प्रभाव मतुल दाता पिवक्ता क्षमः सदमत्याशरणताञ्जलिपुट सम्प्रार्पितो श्री प्रभु श्रीमत् साइ परेश पाद कमला नान्य शरण्यं मम साइरूपधर राघुत्वम भक्तम प्रभु योपहत चेत श्रोधे चिन्तयाम्यमर समुदा शरत्सु दाशु प्रतिमामृकाशौ कृपात पात्रौ तव साय नाथ त्वदीयपादाब्ज सुमाश्रिता ना स्वच्छाय यातापमपाकरोतु उपासनादैव सुतस्व रमेन्मनोर्मे तव पादयु ृंग यथाजे मकर अनेक जन्मार्जित पाप संशय भवे भवत पाद सरोज दर्शना शर्वान्न पाराज पुंज का प्रसेद साये सर्गुरो श्री साईनाथ चरणामृत पोत दित्ता सत्पाद सेवनरता सततञ्च भक्त्या संसार जन्य धृतौ कैवल्यधाम परमं समवाप्नुवन्ति सूत्रमेतत्परेर्वत्या यो नरस्वम्बरासरा सद्गुरु साईनाथस्य कृपा पात्रं त्वमेध्रुवरचरणतं वा कायजं कर्मदं वा श्रवणनयनदं वा मानसं वा परार्द विदितमविदितं वा सर्वमेतत् क्षमस्व जय जये श्री प्रभु सायनाथ श्री सचनानन्द सद्गुरु सायनाथ महाराजे रा सदगुरु साईनाथ महाराज